వెట్రివేల్ మురుగనికి హరోం హర. శ్రీ సుబ్రహ్మణ్య అష్టకం. హే స్వామినాథ కరుణాకర దీనబంధో శ్రీ పార్వతీశ ముఖ పంకజ పద్మబంధో శ్రీశాదిదేవ గణపూజిత పాదపద్మ వల్లీశనాథ మమ దేహి करावलम्बम्. देवादिदेव सुतदेव गणादिनाथ देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीशनाथ मम देहि करावलम्बम्. नित्यान्नदाननिरताखिलरोगहारिन् तस्मात् प्रदानपरिपूरितभक्तकाम श्रुत्यागमप्रणववाच्य निजस्वरूपा वल्लीशनाथ मम देहि करावलम्बम्. क्रौञ्चासुरेन्द्रपरिखण्डनशक्तिशूला पाशादिशस्त्रपरिमण्डितदिव्यपाणे श्रीकुण्डलीशधरतुण्डशिखीन्द्रवाहा वल्लीशनाथ मम देहि करावलम्बम्. देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीशनाथ मम देहि करावलम्बम्. हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारकजयामरबृन्दवन्ध्या वल्लीशनाथ मम देहि करावलम्बम्. पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथ वल्लीशनाथ मम देहि करावलम्बम्. श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं सिक्त्वा तु मामवकलाधरकान्तिकान्त्या वल्लीशनाथ मम देहि करावलम्बम्. सुब्रह्मण्याष्टकं पुण्यं यः पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः. सुब्रह्मण्याष्टकमिदं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति. इति श्री सुब्रह्मण्याष्टकं सम्पूर्णम्.